अपुनः श्रवं कृताः तु देवी स्तुति श्रीविष्णु उवाच नमो देवी महामाये सृष्टिसंहारकारिणि अनादीनि धने चण्डी मुक्तिमुक्तिप्रदे शिवे न ते रूपं विजानामि सगुणं निर्गुणं तथा चरित्राणि कुतो देवी सञ्चातितानि यानि ते भुतो मयातीत्य प्रभावाश्चातिदुर्घटः यदहं निद्रयालेन सञ्जातोऽस्मि विचेतनः ब्रह्मणा चातियत्नेन बोधितोऽपि पुनः पुनः न प्रबुद्धा सर्वथाहं सङ्कोचितरीन्द्रियः अचेतनत्वं सम्प्राप्ता प्रभावात्तवचाम्बिके त्वया मुक्ता प्रवृत्तोऽहं युद्धं च बहुधा कृतं श्रान्तोऽहं न च तौ श्रान्तौ त्वया दत्त वरो, वरो। ब्रह्माणुं हन्तु मायातो दानवो मदगर्वितो आहुतौ च मया कामं द्वन्द्वयुद्धायमानदे ऋतं युद्धं महाघोरं मया ताभ्यां महार्णवे मरणे वरदानन्ते ततो ज्ञातं महाद्भुतं ज्ञात्वाहं चरणं प्राप्तस्त्वमाद्य चरणप्रदामि साहाय्यं कुरु मे माता किं नोऽहं युद्धकर्मणा दृप्तो तो वरदानेन तव देवातिनाशने